न्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिज्ञा निर्मुक्तम् नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषाध्यात्मकं ब्रह्मतत्त्वं तत्तावद्भावि साक्षात् गुरुपवनपुरे अनन्दभागि जनाना एवं दुर्लभ्यवस्तुन्यपि सुलभदया हस्तलभ्येयदन्हद तन्वा वाचादिया वा भगति पद भगत जनः शुक्रदैव स्तुरेयम् एते स्थिरतरमनसा विश्वपीडापहत्ते निःशेषात्मानमेनं गुरुपवनपुरादेशमेवाश्रयाम सत्त्वं तत्तत्पराभ्यां परिकलनतो निर्मलं तेन तावन् भूतेर्भूतेन्द्रियसे बभुरिविबहुशः श्रूयते व्यासवाक्यम् तस्य चत्वाद्यथा चिदपरसुभचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्दे श्रुतिमतिमधुरे सुग्रहे विग्रहेते निष्कम्भे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लेनानेकमुक्ता बलिसुभगदमे निर्मलब्रह्म सिन्धो कल्लोलोलासतुल्यम् खलु विमलतरं स त्वमामुस्तदात्मा कस्मा नो निष्कलस्त्वं सकल इति वचः तत्कलासेव भूमन् न निष्करणमजभजसे भजसे यत्क्रियामीक्षणाख्या तेनैवो देति लीना प्रकृतिरसदिकल्पाभिकल्पाधिकारे तस्या संशुद्धमंशं कमपि तमतिरोधाय सत्त्वरूपम् सत्त्वम् धृत्वा ददासि स्वमहिमविरूपम् तत्तथ्ये प्रत्यग्रधारा दरललितकलायावी केलिकारम् लावण्यस्यैकसारमि सुहृतिजनदृशा पूर्णपुण्यावतारमि लक्ष्मीनिशङ्गलीला निलय नममृतस्यन्दसन्दोहमन्दः वपुरनुगलये मारुतागारनाथा कष्टादे सृष्टिचेष्टा बहुतरभव हे दावहा जीवभाजा इत्येवं पूर्वमालोचिदमजिदमया नैव जाने नोच्चे जीवा कथं वा मधुरतरमिदम् त्वत्त्वपुञ्जिन्द्रसान्द्रम् नेत्रैः श्रोत्रैष्वपीत्वा परमरस सुधा बोधिपूरेरमेरन् नम्राणाम् सन्निधत्ते सततमपि पुरस्तैर्यभ्यर्थितानपि अर्थान् कामानजस्रम् वितरसि परमानन्दसान्द्रां सान्द्रां च इत्थं लभ्यो निरवधि कपलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवारी द्रुममभिलष दिव्यर्थमठिब्रजोऽयं कारुण्या तामन्यम् ददति खलु परे स्वात्वदत्त्वं विशेषात् ऐश्वर्यादीशधन्ये जगति परजने स्वात्मनोऽसीश्वरस्त्वं तैश्वर्यारमन्दि प्रतिपदि मधुरे चेदनास्पीतभाग्या त्वां चात्मा राम एव त्वदितुलगुणगणाधारशौर्ये नमस्ते ऐश्वर्यं शङ्करादीश्वरविनियमनम् विश्वतेजोहराणा तेजः संहारि वीर्यं विमलमपि यशो निसृशैशोपगीतम् अङ्गा सङ्गा सदा श्रीरकिलविदसि न क्वामिदे सङ्गवार्ता तद्वारा मुरहर भगवत् शब्दमुख्याश्रयोऽसिः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिज्ञा निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरु ब्रह्मतत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे अनन्दभागि जनाना एवं दुर्लभ्यवस्तुन्यपि सुलभतया हस्तलभ्येयदन तन्वा वाचादिया वा भजति मद जनः शुक्रतैव स्फुटेयम् एते तावद्धयन्तो स्थिरतरमनसा विश्वपीडापहत्ये निश्शेषात्मानमेन गुरुपवनपुरा देशमेवाश्रयामग सत्त्वं निर्मलं तेन भूतेर्भूतेन्द्रियसे बभुरिति बहुशः श्रूयते व्यासवाख्यं तस्य चत्वाद्यथा चिदपरशुभचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यार वन्दे श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्भे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्ता बलिसुभगदमे निर्मलब्रह्मसिन्धो कल्लोलोलासतुल्यं खलु विमलतरं स त्वमामुस्तदात्मा कस्मा नो निष्कलस्त्वं सकल इति सत्कलासेव भूमन् न व्यापारोऽपि निष्करणमज भजसे यत्क्रियामीक्षणाख्या तेनैवो देति लीना प्रकृतिरसदिकल्पा विकल्पादिकारे तस्या संशुद्धमक्षं कमपि तमतिरोधाय तं सत्त्वरूपम् सत्त्वं त्वं धृत्वा ददासि स्वमहिमविभवाकुण्ठ वैकुण्ठरूपं तत्तथ्ये प्रत्यग्रधारा दरललितकलायावलीकेलिकारं लावण्यस्यैकसारं सुहृदिजनदृशा पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्गलीला निलय नममृतस्यन्दसन्दोहमन्दः सिञ्जः सञ्जिन्दताना वपुरनुगलये मारुतागारनाथा कष्टादे सृष्टिचेष्टा

नम्राणां सन्निधत्ते सततमपि पुरस्तैर्यभ्यर्थितानपि अर्थान् कामानजस्रम् पितरसि परमानन्दसान्द्रां ददिञ्च इत्थं निःशेष लभ्यो निरवधिकपलः पारिजातो हरे त्वं क्षुद्रं तं चक्रवारी द्रुममभिलष दिव्यर्थमठिभ्रजोऽयं कारुण्यातामन्यं ददति खलु परे स्वात्त्वदत्वं विशेषात् ऐश्वर्यादीशदन्ये जगति परजने स्वात्मनोऽसीश्वरस्त्वं तैश्वर्यारमन्दे प्रतिपदि मधुरे चेदनास्पीतभाग्या त्मा राम एव त्वद् तुलगुणगणाधारशौर्ये नमस्ते ऐश्वर्यं विश्वते विश्वतेजोहराणाम् तेजः संहारि वीर्यं विमलमपि यशो निःस्पृशैशोपगीतम् अङ्गासङ्गा सदा श्रीरकिलविदसि न क्वामि दे सङ्गवार्ता तद्वारा भगवत् शब्दमुख्याश्रयोऽसिः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द सान्द्रानन्दाबोधात्मकमनुपमितम् कालदेशावधिज्ञा न मुक्तं नित्यमुक्तं निगमशतसहस्रेण न भास्यमानम् अस्पष्टं दृष्टमात्